Welcome to Mithila TV. आप देख रहे हैं मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा, रोहिणी सेक्टर 16 से सीधा प्रसारण मिथिला टीवी। मिथिला टीवी के तमाम दर्शकों को स्वागत है और आपसे निवेदन भी है कि आप सीधा प्रसारण जो देख रहे हैं, इसे देखें और चैनल को सब्सक्राइब करें और अधिक से अधिक लोगों तक इसको शेयर करें। अभी मैं आपको दिखा रहा हूं सेक्टर 16 से दुर्गा पूजा का सीधा लाइव प्रसारण। अभी आप देख रहे हैं दुर्गा की भव्य मूर्ति। आज दुर्गा की मूर्ति की जो मुख ढकी हुई थी, वो आज खुल चुकी है। सबसे पहले मैं आपको दर्शन कराया दुर्गा जी के और उनके परिवार, सब परिवार दुर्गा है यहाँ। मिथिला टीवी के तमाम दर्शक के आज स्वागत है। अपने देख रहल छी एखन सेक्टर 16 से सीधा प्रसारण, मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के सीधा लाइव प्रसारण। आइ एहिठमन महिला खोइछ भरि रहल अछि, खोइछ भरऽ के कार्यक्रम और संस्था के कतेक खोइछ भरेला तकर एकटा प्रमाण देख सकै छी। मंच पर जतेक के साड़ी के ढेर देखाई दऽ रहल अछि, ओ खोइछ भरऽ के द्वारा आयल अछि। आइ महिला एहिठमन खोइछ भरलथि है, प्रत्येक साड़ी के खोइछ भरल के आयल अछि। अपने देख रहल छी खोइछ भरल के साड़ी अछि, खोइछ भरल के साड़ी अछि, खोइछ भरल के साड़ी, खोइछ भरल के कार्यक्रम चलि रहल अछि। महिला नीचा में खोइछ भरि रहल छथि, अपने देख सकै छी। मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के खोइछ भरऽ के कार्यक्रम चलि रहल अछि एखन। Check, hello, check one. Mithila सेवा संस्थान द्वारा खोइछ भरऽ के कार्यक्रम चलि रहल अछि। अपने देख रहल छी महिला केना खोइछ भरै छै। Hello, two, hello. कार्यकर्ता महिला और पुरुष दुनू खोइछ भरऽ वाली के लेल सहयोग करऽ के लेल केना तत्पर छथि। संस्था द्वारा जे व्यवस्था है ओ उत्तम कोटि के व्यवस्था है, कोनो परेशानी नहीं भऽ रहल है महिला के। बेर बेर अपन खोइछ भरि रहल छथि, अपना इच्छा अनुसार अपना मन के अनुसार खोइछ भरि कऽ संतुष्टि जखन हुनका भऽ जाइ छनि तखन ओ उठै छथि और अपन गंतव्य स्थान पर जाकऽ बैसै छथि। अपने देख रहल छी मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के सीधा प्रसारण सेक्टर 16 रोहिणी से। हेलो, हैं? क्या चेक किया था? स्पीड नहीं। एरोप्लेन मोड को खोल दिया था, स्टार्ट कर दिया था। क्या करूँ, फिर एरोप्लेन मोड खोल बंद तो वीडियो बंद हो जाएगी। सबके खाली है बोतल ये देख रहल छी मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के सीधा लाइव प्रसारण सेक्टर 16 रोहिणी से। ई जे भेंट देख रहल छी वस्त्र और वस्त्र में बान्हल एक मोटरी, ई खोइछ अछि। आइ दुर्गा जी के खोइछ भरा रहल अछि, महिला द्वारा खोइछ भरल जा रहल अछि। ई खोइछ एतेक भरल गेलै जकर ई ढेर लागल अछि। मंच के ऊपर जे ढेर देखे छी ओ महिला द्वारा भरल खोइछ के ढेर अछि। Durga Bhavani Angana Kali Bhavani Angana Durga Bhavani Lale चम चम के हाथों पे चूड़ा, चम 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 के हाथों पे दम दम के हाथों पे दम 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 के मेरी सजी रही मेरी मैया ने उनके माया संभाली न जाए, उनके बिना संभाली न जाए। लाल लाल हरे हरे नगर चले पाए, दिल घबराए, दिल घबराए, देर ना हो जाए कहीं, देर ना हो जाए, देर ना हो जाए कहीं, देर ना हो जाए। मेरी मैया ने संभाली न जाए, उनके लाली संभाली न जाए। लाल हरे नगर लाल लाल हरे हरे नगर चले पाए, दिल घबराए, दिल घबराए, देर ना हो जाए, देर ना हो जाए, देर ना हो जाए, देर ना हो जाए। मेरी मैया ने पहनी है चूड़ा, मेरी मैया ने पहनी है चूड़ा, उनके मेहंदी संभाली न जाए, उनके मेहंदी संभाली न जाए। लाल लाल हरे हो लाल लाल हरे हरे संभाली न जाए, सारी संभाली न जाए। जाए, लाल लाल हरे हरे नगर जाए, लाल लाल हरे हरे नगर झलकाए। राजा दिल घबराए, राजा दिल घबराए, देर ना हो जाए कहीं देर ना हो जाए, देर ना हो जाए कहीं देर ना हो जाए। दरबार की जय। जाने में आनंद आता है, जाने में आनंद आता है। दीपक बनो हम बाती बनो, तुम दीपक बनो हम बाती बने, मेरा दीपक बनो हम बाती बने, मेरा दीपक बनो हम बाती बने। जले जाने, जय हो, जले जाने में आनंद आता है, जले जाने में आनंद आता है। मैया सजती रहो हम सजाते रहे, मैया सजती रहो हम सजाते रहे, हम सजाने में आनंद आता है, हम सजाने में आनंद आता है। तुम सागर बनो हम लहरें बने, तुम सागर बनो हम लहरें बने, मैया सागर बनो हम लहरें बने, मैया सागर बनो हम लहरें बने। दूर जाने, दूर जाने में आनंद आता है, दूर जाने में आनंद आता है। मैया सजती रहो हम सजाती रहे, मैया सजती रहो हम सजाती रहे, हम सजाने में आनंद आता है, हम सजाने में आनंद आता है। तुम्हें मैया बनो हमें बेटी बनो, तुम्हें मैया बनो हमें बेटी बने। माँ कहने जय हो, माँ कहने में आनंद आता है, माँ कहने में आनंद आता है। मैया सजती रहो मैं सजाती रहूं, मैया सजती रहो मैं सजाती रहूं, मैं सजाने में आनंद आता है, मैं सजाने में आनंद आता है। तुम सुनती रहो सुनाते रहे, मैया सुनती रहो हम सुनाते रहे, मैया सुनती रहो। बिजली ऑपरेटर, बिजली वाले जहाँ कहीं हो जल्दी पंडाल में पहुंचो मेरी भाई। बिजली वाले जल्दी जल्दी इमरजेंसी है, यहाँ आ जाओ जरा माता के पंडाल के पास। प्रदीप बिजली वाले आता है, मैया सजती रहो हम सजाते रहे, मैया सजती रहो हम सजाते रहे, हम सजाने में तार वहाँ खुला हुआ है, करंट चालू है, उसको देख। आता है। जगदम्बे तेरे द्वार। प्रेम से बोलिए दुर्गा महारानी की, दुर्गा महारानी की, दुर्गा महारानी की। आज सब भक्त के मिथिला सेवा संस्थान के तरफ से हार्दिक अभिनंदन है। मात्र शक्ति जे खोज भरे छी तिनका सबसे आग्रह है, खोज भरला बाद प्रसाद फल नहीं बनते अपने साथ। और पूजा कला के बाद फल बाहर कर दियो। आज दीप है ना, बड़ा सावधानी के लाभ कारपेट गेल गेलै है। ई राखल होइ गेल छै कत्ता के तक राखल राखल द्रौपदी पूजा केलाक के बाद। तऽ ताहि लेल आग्रह आइ के विशेष ध्यान रखियौ। खोंइछ भरला के बाद प्रसाद आ ठीक से लऽ लिअ, अपन एड्रेस नाम पता लिखा दियौ। ओहिठाम कार्यकर्ता बैसल छथिन मिथिला सेवा संस्थान के। तखन अपन खोंइछ भरला के उपरांत अपन नाम और पता जरूर लिखा दिअ आ ओहिठाम से प्रसाद लऽ लिअ। हेलो, जय माता दी। कोषाध्यक्ष मिथिला सेवा संस्थान, कोषाध्यक्ष मिथिला सेवा संस्थान अनिल मिश्रा जी, जहाँ कहीं हो आप कृपया हमसे संपर्क कीजिए। कोषाध्यक्ष मिथिला सेवा संस्थान अनिल मिश्रा जी, बल्कि हम के लिए वहां पे। Yeah. यो ब्राह्मण कखना मनबै छै यौ ब्राह्मण। जाने। मंत्र जप तप पूजा के विधि दानी, पूजा के विधि दानी। मनोरथ पूरा करो दानी, पूरा करो दानी। बैसल से खोलू में खोलो में के महिमा हम सुनै छी कनि बजा को गाबै छी हम नचारे लापे Hello, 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 teacher. Hello. Mic वाला मिस्त्री का बजाओ। माइक वाला मिस्त्री कतऽ छी? माइक वाला मिस्त्री। दर्शन के हेलो, की सब भऽ गेलियै आब? अच्छा आबै छै। एखन अपने देख रहल छी राजकुमार मैथिलानी द्वारा मैथिलानी भगवती के दरबार में आबि कऽ अपना मोनक बात गीत के माध्यम से रखलथि, अपन मोनक बात भगवती के सुनेलथि गीत के, मैथिली गीत के माध्यम से। अपने देख रहल छी मिथिला सेवा संस्थान द्वारा आयोजित Durga Puja live coverage Rohini sector 16 से। आब किछुए देर में एतऽ हवन के कार्यक्रम शुरू होमय जा रहल अछि। हम अपने के देखा रहल छी मिथिला टीवी पर सीधा लाइव प्रसारण सेक्टर 16 रोहिणी से मिथिला सेवा संस्थान द्वारा आयोजित कार्यक्रम खोइछ भरऽ के कार्यक्रम आब समापन के तरफ बढ़ि रहल अछि। धीरे धीरे आब महिला के खोइछ भरऽ के कार्यक्रम समाप्त भऽ रहल अछि और एक क्या गोटे कहियौ? यज्ञक हवनक तैयारी भऽ चुकल अछि। आब अपने हम लऽ चलै छी यज्ञ मंडप पर, जतऽ पंडित यज्ञ करऽ के लेल, हवन करऽ के लेल तैयार छथि और हम अपने ओतऽ से सीधा प्रसारण अपने के देखायब हवन के। लाबो लाबो मनी, हमो लाबो मनी, चारि गो जमा ला चारू आदमी लाबो, हम जनउ छै। मिश्रा जी अहाँके भेटल, अहाँ आनलहुँ अपन करेला हिनका सबहक। आँय अच्छा कहलकै सम गच्छध्वम सम वदध्वम सम वो मनांसि जानता। रावण हो जनउ भेलै। अबैया। अंकित अरे माधव एक हेलो। एतऽ शुरू करै छी, रुकि जाउ। हैया हम लेलियै 5, अहाँके 3, हिनका 3, 6 ने महादेव गोविंद 5 या 3 5। की गोत्र छी? वत्स 5। हाँ ए मनीष तोरा भेलो 5। यौ भाई हाँ भारद्वाज 3 3 अकर भेलै अंकित का 3। हैं और के छियै यौ? अब चेक करो। मिथिला सेवा संस्थान द्वारा दुर्गा पूजा के अवसर पर आज हवन के कार्यक्रम अब थोड़े ही देर में शुरू होने वाला है। मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के हवन कार्यक्रम अब कहीं देर बाद शुरू होने जा रहा है। अपनी सीधा प्रसारण रोहिणी सेक्टर 16 सीधा प्रसारण हवन कार्यक्रम। नहीं पूछा है तो क्या करेंगे? तो बच्चे थे सब गोटे हाथ में जल लिया कहला संजीव जी पैसा रख लियो जल लिया। जय महादेव। जल परमेव अपवित्र पवित्रो वा सर्वावस्था पुंडरीकाक्षम स्वबाह्य आभ्यंतरः शुचिः। ओम पुंडरीकाक्षः पुनातु। ओम पुंडरीकाक्षः। ओम पुंडरीकाक्षः पुनातु। जय गंगा नारायण, जय गंगा नारायण, जय गंगा। आचमन करू, कनिक जल लऽ कऽ 3 बेर नमः, ओम माधवाय नमः, ओम नारायणाय नमः। हाथ धो लिया वाम भाग में, वाम भाग में हाथ धो। ओम ऋषिकेशाय नमः, गोविंदाय नमो नमः। बामा पैर को उठा कर 3 बेर ठोकू, बामा पैर को उठा कर 3 बेर ओम फट ओम फट ओम फट। आब शिखा बंधन गायत्री मंत्र पढ़ कर 3 बेर गायत्री मंत्र से शिखा का बांधू। ओम भोर भुव स्वः। आगा अपने कहबै। बौआ बाधा उच्चारण कर। हाँ भेल शिखा बंधन। आब चानन करू सबके। एक गोटे माइक ले ले बौआ रे, माइक। ओम चंदनस्य महते पुण्यं पवित्रं पापनाशनं आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। ओम चंदनस्य महते पुण्यं पवित्रं पापनाशनं आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। हो गेलनि? एक बार और कह दियौ। ओम चंदनस्य महते पुण्यं पवित्रं पापनाशनं आपदां हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। वाम हस्तेन पीला सरसप आदाय। ओम अपसर मंडिते भूता ये भूता भूमि संस्थिता ये भूता विघ्न कर्तारा ये नश्यन्तु शिवाग्रया अपवक्रामन्तु भूतानि उषाचा सर्वतो दिशा स्वामविरोधेन पूजा कर्म समारभे ब्रह्म कर्म समारभे। कहियो दुर्गा कर्म कर्म समारभे समारभे दुर्गा दुर्गा होम होम समारभे समारभे। दुर्गा जोर से कहियो प्राच्यै नमः प्राच्यै नमः प्राच्यै नमः उदिच्यै नमः उदिच्यै नमः उदिच्यै नमः वाच्यै नमः वाच्यै नमः ईशानाय नमः ईशानाय नमः अग्नये नमः अग्नये नमः वायुभ्यै नमः वायुभ्यै नमः नैऋत्यै नमः नैऋत्यै नमः वायव्यै नमः वायव्यै नमः ऊर्ध्वायै नमः ऊर्ध्वायै नमः ऊर्ध्वै नमो नमः। हाथ धो लिया। अखंड ज्योत जल रहल यऽ, सब गोटे ज्योत का प्रणाम। अंतर्व्यस्ते प्रणाम करो। ओम चंद्रमा मनसो जातशत्रुः सुहृतो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निराजायत। ओम प्रत्यक्ष प्रदीपाय नमो नमः। आब भ गेल। चलू सीधा आबि जाउ परिस्तरण में कुशकंडिका पर। ततो यथा परिमिते कुशकेशादि रहिते हस्तपाक चतुरंग लक्षित समृद्धि निर्मिते सात्व शुद्ध कुंडले स्थंडिले वा चतुरस्राम भूमि त्रिभे त्रिभे। कुशैः परिसमुह्य तान कोशान ऐशान्याम परित्यज्य। सब गोटे कहियो वम वम इत्यमृत बीजम उच्चार्येण गोमयोदकेन उपलिप्य खादृप्सुमूलेन प्रागाग्रम प्रादेश मात्रम उत्तरोत्तर क्रमेण त्रिर उल्लिख्य उल्लेखेन क्रमेणैव पढ़बै ह्रीं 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 इति माया बीजम उच्चार्यन अनामिका अंगुष्ठाभ्याम मृदम उद्भिद्य उदकेन निवजी पाणिभ्याम अभ्युक्ष्य सदाचार पंच महायज्ञ आदि क्रियावताम ब्रह्म क्षत्रिय विषाम गृहान कांस्य पात्रे अस्ति, कांस्य पात्रे अस्ति। हाँ ददातु। नवीन शराबेवा संपूतेन अग्निम आनीय कुंडस्य अस्खंडलस्य वा आग्नेयाम निधाय। सब गोटे फूट फट जलाबहु। हरे महा अग्निम दूताम पुरो दधे हव्यवाहमुपभुवे देवान् आसादयादिह। ओम अग्निम दूताम पुरो दधे हव्यवाहमुपभुवे देवान् आसादयादिह। बोलिए अग्नि देवता की जय, भगवान की जय। अग्नि का ध्यान करो, सब गोटे हाथ जोड़ो। ओम चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अत्यत्रिधावतो वैकावो घोरवीतिमहो देवो मत्या ध्यानार्थ ध्यान पुष्पाणि समर्पयामि। सब गोटे पढ़ियो हाथ जोड़ कर अग्नि देवता का ओम ओम भूर्भुवस्व ओम भुवस्व अग्नि अग्नि वैश्वानर वैश्वानर शांडिल्य गोत्र शांडिल्य गोत्र। अग्नि का गोत्र की छियै? शांडिल्य। देखियो ध्यान रखबै। हाँ शांडिल शांडिल्य असित असित देवल देवल इति इति प्रवर त्रिप्रवर। हाँ वएह जे एखन प्रवर कहै छलहुँ हुनकर त्रिप्रवर छै। भूमि भूमि मातः मातः के छियै माता? भूमि। वरुण पितः वरुण पितः साक्षात वरुण देवता पिता। मेघध्वज प्रांगमुख प्रांगमुख मम मम सम्मुखो सम्मुखो पूजा करू बौआ सुमेश। जल एतानि पाद्यार्घ स्नानीय पूर्णाचमनीयानि समर्पयामि। ओम भूर्भुवस्वः अग्नये नमः। इदं सर्वोपचारार्थे गन्धाक्षत पुष्पाणि समर्पयामि। धूपमाध्यापयामि दीपं दर्शयामि च नमः। यथाभागं नैवेद्यं समर्पयामि। नैवेद्यान्ते मुखशोधनार्थं जलाचमनीयं समर्पयामि। सब गोटे प्रणाम करबै पढ़। ओम ओम अग्नि अग्नि प्रज्वलितं प्रज्वलितं वंदे वंदे जातवेदं जातवेदं हुतासनं हुताशनं हिरण्य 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 वर्ण वर्ण ममलं ममलं समृद्धं समृद्धं विश्वतो विश्वतो मुखा। मुखा। देव अग्नि देवता की जय। सब गोटे का हाथ में संकल्प दियो, छोड़ दियो। आगा होकर। हाँ एकदम लिए संकल्प हाथ में पाए जल आ प्रधान जजमान कुश सहित पढ़ियो। ओम अद्य आश्विने मासे शुक्ले पक्षे महानवम्यां शुभ पुण्य तिथौ सकल जनानां एतत् पूजा उपकारकाणां सर्वेषां प्रतिनिधिर् भूत्वोऽहम्। आप अपन अपन गोत्र अपन अपन नाम अस्य सतचंडी महायज्ञस्य परिपूर्णता हेतवे तद्दशांश अद्य अस्मिन् क्षणे अद्य अहं भगवती दुर्गा देव्याः कृपा प्राप्ति कामन्याः सावर्णिः सूर्यतनयो ये मनुः कथ्यते श्रमः इत्या आदि आरभ्य सावर्णिर् भविता मनुः इत्यन्तम दुर्गा सप्तशती होम कर्म कर्मणा सांगता सिद्ध्यर्थं तदंगत्वेन अस्मिन् होम कर्म कर्मणि भुवरे त्वं मे ब्रह्मा भव। अब अपना अपना आगा में पात पर सब गोटे रख लिया आ सो में अग्नि के ऊपर से घुमाकर ब्रह्मा के पास रख दीजिए। ब्रह्मा जी को प्रणाम करो सब गोटे। ओम ब्रह्मा ज्ञानम प्रथमं पुरस्तादेशे मातः दूरतो वेन आवह समुद्र्या उपमा अद्यविष्टाः सतश्च योनिव सतश्च विवः। ओम ब्रह्मणे नमः। ततः परम महा चलो षोडश दर्भम आदाय वटस्तरणं चतुर्भिर आग्नेयाद ईशानान्तरम् उत्तराग्रे झटिति पूर्वकं दद्यात्। उत्तरा ब्राह्मणो अग्नि पर्यन्तं प्रागाग्रे नैऋत्याद वायव्यान्तरम् उत्तराग्रे अग्नितः प्रणीता पर्यन्तं प्रागाग्रे परिष्करणं कुर्यात्। एक बाल्टीन जल चीनी घोरि कऽ राखल जाय ओहिठाम। कमिटी सुनै छियै? क्यों नहीं छथि? एक बाल्टीन जल शुद्ध साफ कऽ कऽ चीनी घोरि कऽ शरबत एतऽ राखल जाय। झटिति शीघ्र, कारण अग्नि देवता लागि रहल छथिन, हुनका शरबत चाही। हाँ हाँ आब भऽ गेल परिश्रम। ततः ब्रह्महस्ताय नमो हरे हरे हरे। Radhe Radhe. Mithila सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के उपरांत यज्ञ कार्यक्रम सेक्टर 16 रोहिणी से सीधा प्रसारण मिथिला टीवी पर अपने देख रहे छी। आप देख रहे हैं मिथिला टीवी पर सीधा प्रसारण सेक्टर 16 रोहिणी से मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के उपरांत यज्ञ के कार्यक्रम। भऽ गेलै, चलू ततः ब्रह्महस्ताय नमो नमः भऽ गेलै हौ। ततः गन्धाक्षत पुष्पाणि समर्पयामि। ततः उपाय कुशान वाम हस्ते कृत्वा प्रजापतिं मनसा ध्यात्वा तूष्णीम अग्नौ घृतात्तः समिधस्तिस्रः। छिपे खड़ा होकर खड़ा हो जाओ, चुप चाप छोड़ दियो। अन्वारब्धः गंधाक्षत पुष्पाणि आदाय प्रणता पात्रा पूर्ता कृत्वा वारिणा परिपूर्य कुशत्रेण आच्छाद्य ब्रह्मण मुखम अवलोक्य बस। हाँ, अब गंधाक्षत पुष्पाणि आदाय पुनः हाथ में मेखला पूजनम प्रथमम उपरि मेखलायाम। ओम ब्रह्म ज्ञानम धर्मं पुरस्ताद् मातः वेन आवह समुद्या उपमा अस्य सदस्यो निमः सविवाह। ओम भूर्भुवस्सुः उपरि मेखलायाम ब्रह्मणि नमः पूज आवाहयामि स्थापयामि पूजयामि। मध्ये ओम कृष्णो राधा रामस्य विष्णो हरे विष्णु हरे विष्णु हरे वैष्णवस्य विष्णवे त्वा। मध्य मेखलायाम विष्णवे नमः आवाहयामि स्थापयामि पूजयामि। आधा रुद्राय ध्यान रुद्र का ध्यान महादेव का ध्यान। हरे हे राम नमस्ते रुद्रमाय नमः नवे नमः बाह्यामुदे नमः भवाय नमः भवाय नमः शंकराय नमः शराय नमः शिवाय शिवतराय च। रुद्राय रुद्रमाय स्थापयामि पूजयामि। ततः योनि ध्यान योनि का ध्यान। हरिः ओम अम्बे अम्बे जयम्बारिणे नमः नयति कषणा सहस्रस्वमः सुभद्रिकां काम्बीरवासिनी मा ओम भूर्भुवः स्वः योन्यै नमः योनि अवायामि स्थापयामि पूजयामि। ओम मनो ज्योतिर्सुखदाम अभवत अतः परम सर्व प्रायश्चित्त विध होमः। प्रथमम प्रजापति मनसा ध्यात्वा अग्नेर उत्तर भागे, अग्नेर उत्तर भागे प्रजापति ध्यात्वा मनसी ओम प्रजापतये स्वाहा। जल में इदम प्रजापतये। अब तदनंतरम अग्नेर दक्षिण भागे ओम अग्नये स्वाहा। इदम अग्नये इदम नमः। ओम सोमाय स्वाहा। इदम सोमाय इदम नमः। ओम इंद्राय स्वाहा। इदम इंद्राय इदम नमः। ओम भो स्वाहा। इदम अग्नये इदम नमः। ओम भुवः स्वाहा। इदम वायवे इदम नमः। ओम स्वस्वाहा। इदम सूर्याय इदम नमः। यथा पुनः वक्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अवयासि सीताय यष्टोऽग्निगमः सोऽसुजानो विश्वादेकादुषे इदमग्निभवनाभ्यामिदं नमः। ओम सदुन्दो अग्ने मम भगवती विश्वास्यावसो विश्वावेतनो वरुणकुन्दलानो वीवृणीकगुणसवो न इह स्वाहा। इदमग्निभवनाभ्यामिदं नमः। ओम अयास्याग्नेयस्य नविसतिमास्य इदमग्नये इदं नमः। जय जय सदं वरुणाय सहस्रं मुञ्चन्तु मरुतः स्वर्गाः स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यश्च नमः। ओम उदुत्तमं वरुणवासं सुतमाधवं विमलमकुसधाय अरामयमादिजनत् तवानागसो अदितये स्याम स्वाहा। इदं वरुणाय अदितये शान्तिर्भवतु वारिका सुशान्तिर्भवतु वारिका। अतः परं महासंघटे आहुति सावधानाः सर्वेषां होतारः सावधाना एकाग्रचित्तेन एकस्वरेण आहुतिं दद्यात्। एक साथ आहुति जाना चाहिए भगवती का ध्यान करते हुए। एतऽ राखल जाउ। ब्रह्मा के बगल में भागले चलो। हवामहे प्रियाणां प्रियपतिगुं हवामहे निहीनां निधिपतिगुं हवामहे वसो मम हवयानि गर्वधमा त्वमजासि गर्वधं वा। ओम गणपतये स्वाहा। ओम अम्बे अम्बे जयम्बालिके नमः नयति कषणा ससद्वनः सुभद्रिकां काम्बीरवासिनीं वा। ओम गौर्यै स्वाहा। स्वाहा। ओम वरुणाय स्वाहा। स्वाहा। ओम पंचोंकाराय स्वाहा। स्वाहा। यै स्वाहा। स्वाहा। यै स्वाहा। स्वाहा। ओम गणेश सहित गौर्यादि षोडश मातृकेभ्यः स्वाहा। स्वाहा। ओम श्रियादि सप्तहृत् मातृकेभ्यः स्वाहा। स्वाहा। ओम चतुष्षष्टि योगिनीभ्यः स्वाहा। स्वाहा। ओम महावासुक्यादि अष्टकुल नाग देवताभ्यः स्वाहा। स्वाहा। ओम वास्तुस्वति देवताभ्यः स्वाहा। स्वाहा। ओम सप्तचिरंजीवनेभ्यः स्वाहा। स्वाहा। ओम मार्कण्डेय स्वाहा। स्वाहा। ओम अरुन्धते सहित। यमादि सप्तऋषिभ्यः स्वाहा। स्वाहा। ॐ चं चित्रबाल देवताभ्यः स्वाहा। स्वाहा। ॐ सर्वसख्यै स्वाहा। स्वाहा। ॐ ग्राम देवताभ्यः स्वाहा। स्वाहा। ॐ स्थान देवताभ्यः स्वाहा। स्वाहा। ॐ विश्व देवताभ्यः स्वाहा। स्वाहा। ॐ कुल देवताभ्यः स्वाहा। स्वाहा। ॐ सर्वेभ्यो देवेभ्यः स्वाहा। ॐ सर्वेभ्यो ब्राह्मणेभ्यः स्वाहा। स्वाहा। ततः परं नवग्रहाय होमः। हरिः ॐ आकस्रेण रजसा वर्तमानो निवेशयन्नमृतं पर्यञ्च हिरण्ययेन सवितारभेन देवो जाति भुवनानि पश्यन्। ॐ सूर्याय स्वाहा। स्वाहा। ॐ एवं देवा असमग्रं सुवर्णं महते चन्द्राय महते ज्येष्ठाय महते जानराज्याय तस्येन्द्रियाय इममभ्यपुत्रममुखे पुत्रमस्य देश एकामोऽपि राजा सोमोऽस्माकं ब्राह्मणानां राजा। चन्द्रमसाय स्वाहा। स्वाहा। हे मातृ ॐ भौमाय स्वाहा। ॐ निर्मलस्वामिने बुधाय स्वाहा। हे बृहस्पति अति अनर्यो आय ॐ बृहस्पतये स्वाहा। स्वाहा। ॐ आनन्दात् परिसुते रसं ब्रह्मणा द्रविवचनां वयः सोमं प्रजापतिः ऋतेन संयमेन्द्रियां विभानकुं सकलं दश इन्द्रियेन्द्रियमेधां वयोभेदां मधु। शुक्राय स्वाहा। स्वाहा। ॐ शान्तो देवी रविशय आगो भवन्तु वीरये सन्तु रविश्रवन्तु नः। ॐ सनये स्वाहा। स्वाहा। ॐ कायाय शुद्रा भुवते सदा सदा प्रतिष्ठया वेदा। ॐ राहवे स्वाहा। स्वाहा। ॐ केते ऋणवन्न चेतवे देशो वचावे ससे समुद्धिरजायताः। ॐ केतवे स्वाहा। स्वाहा। ॐ त्र्यम्बकं जजामहे सुगन्धे पुष्टिवर्धनं मा उर्वारुकमिव वन्दनं कृतोऽमुचेयमामृतोऽमृतम्। सुराय स्वाहा। महादेवाय स्वाहा। ॐ स्कन्दाय स्वाहा। जल्दी जल्दी आहुति होती है। ॐ महाविष्णवे स्वाहा। ॐ ब्रह्मणे स्वाहा। ॐ इंद्राय स्वाहा। ॐ यमाय स्वाहा। ॐ कालाय स्वाहा। ॐ चित्रगुप्ताय स्वाहा। ॐ अग्नये स्वाहा। ॐ स्वाहा। जय स्वाहा। विष्णवे स्वाहा। जय स्वाहा। जय स्वाहा। प्रजापति स्वाहा। सर्वेभ्यः स्वाहा। हरि स्वाहा। कमलय स्वाहा। गुरुराय स्वाहा। वायवे स्वाहा। गुरुमाकाशाय स्वाहा। गुरुर्भुवः स्वाहा। अश्विनैभ्यां स्वाहा। इंद्राय स्वाहा। ॐ अग्नये स्वाहा। ॐ यमाय स्वाहा। ॐ विवै स्वाहा ओम भूर्भुवः स्वाहा करुणाय स्वाहा वायव्यै स्वाहा ओम कुबेराय स्वाहा ओम ईशानाय स्वाहा ओम ब्रह्मणे स्वाहा ओम नारायणाय स्वाहा ओम संख्याता सहस्राणि स्वाहा। होम आब एतेक होम नृत्य कहै छै हरेक व्यक्ति के करबाक चाही जतेक एखन के लिए या छियै नृत्य हो रेगुलर कंटिन्यू हरेक व्यक्ति के करबाक चाही। ये एक डिसिप्लिन है इतना जे एखन के लिए ठीक। आब योगिनी बेटी जे बनेने छियै हुनका लेल 64 योगिनी गावत की कहै छियै आगा नृत्य करत भैरू पावर शक्ति वह शक्ति छथिन 64 योगिनी। दीजिए ओम महा भूर्भुवस्व योगे योगे नमस्तरं भागिमागे भवामहे सखाय इन्द्रमूर्तये। ओम महाकाली नमः स्वाहा महालक्ष्मी नमः स्वाहा महासरस्वती नमः स्वाहा महादेवी नमः स्वाहा महादेवी नमः स्वाहा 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 चलो आप प्रधान देवता भगवती दुर्गा देवता का होम प्रथम ओम बाबा पतये करुणाय स्वाहा स्वाहा ओम कलसा श्री गणेशाय स्वाहा ओम बाबा पतये करुणाय देवता स्वाहा ओम देवत्या देवता स्वाहा श्री महालक्ष्मी स्वाहा श्री महासरस्वती स्वाहा श्री महाकाली स्वाहा ओम गणपतये स्वाहा ओम कार्तिकेयाय स्वाहा ओम रेवंताय स्वाहा ओम अश्ववाहनाय शाश्वरेवंताय स्वाहा ओम गौरी शंकराभ्याम स्वाहा ओम मंडपस्थ आवाहित पूजित समस्त देवी देवताभ्यः स्वाहा ओम महापंचांगपीठस्थ आवाहित पूजित समस्त देवी देवताभ्यः स्वाहा। कर दिए थे माला कर दिए थे माला ने थोड़ा सा निकाल न्यास निकाल न्यास न्यास। तदा सोमायासुराकांतमावते सदा प्रभावी स्वाहा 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 तुम्हारे नाम नाम स्वाहा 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 स्वाहा। स्वाहा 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 ओम अंबायै स्वाहा, ओम अंबिकायै स्वाहा, ओम अंबालिकायै स्वाहा। अद्वितीयोऽध्यायः विनियोगः। पुनः सब हाथ में जल लीजिए। ओम ओम विष्णुवाच स्वाहा। स्वाहा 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 अंबिके मालिके नमानय दिवसः सहस्र स्वरः सुमतिकां कामीनवासिनीं स्वाहा। ओम अंबाई स्वाहा, ओम अंबिकाई स्वाहा, ओम अंबालिकाई स्वाहा। अदत्योत्सवाभ्यां स्वाहा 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 देवाओ स्वाहा भगवत्यागम सर्वकर्म स्वाहा स्वाहा संस्कृता संस्कृता स्वाहा तस्य वित्तदेवे धनलाभि सर्वदा हृदय सर्वसंताप भविता सर्वदा स्वाहा विश्वास स्वाहा इति प्रसादिता देवे नमो देवता पुनः इति वित्ता भद्रकाली भगवान स्वाहा इति भद्रकाली भगवान सम्पूर्ण सायता देवी देवसै दुर्गा देवी स्वाहा स्वाहा ह्रीं स्वाहा ओम जय श्री मार्कंडेय सावंत नमः देवी महामे सक्रारिस्तुति तदुत्सवासीरमार्मणमस्तु हरे ओम अम्बे अम्बे मारिके नमः माया देवशना सहस्र स्वाहा सुभद्रिका अम्बे नवासिहि स्वाहा ओम अम्बायै स्वाहा ओम अंबिकायै स्वाहा ओम अंबालिकायै स्वाहा अरविनियोगः। भाई आज दुर्गा पूजे शाम में गोविंद भाई भाई जे विवाह के शुरू करी को धनी वासी एक आसन पर करो वो तो तने रे कोई दलाली आयो कौन का लिया प्रिय यानी से चारि अध्याय में रुक सकै छी तें कहल हां आबरी से एक बार रुके हां हां रुक लिया हाँ भाई अहाँ सब हमरा सबके तऽ रहैया जे एक बेर शुरू है आ डेढ़ हाँ हर हर महादेव और भाई है और नौ एगो बोतल पीगा हाँ ओना कमिटी तऽ ई 4-5 साल से कहि रहल छी हम एके बेर नहि कहै छियै यौ उठे कहाँ छी हाँ पहिने उठै छलियै अहाँ सब लेकिन हमरा नेतृत्व मे तऽ शायद नहि लगी उठलियै एके बेर बैसलहुँ एके बेर उठलहुँ भेलै लो एकरा हाथ मे लिअ देखियौ ओना शास्त्रे ई गप कहि चुकल छै जै शास्त्र में लिखल छै जे पहिल अध्याय में अहाँ उठि सकै छी किया एहि कारण से दोसर अध्याय कए कऽ उठि सकै छी एहि कारण से फेर से नहि भेल तऽ तेसर चारिम कऽ कऽ उठि सकै छी जेना एखन उठला। आब कहलखिन जे पाँचम में जहन प्रवेश करबह तखन नहि उठबह 13हम तक तऽ 3 बेर तऽ ब्रेक दैये देलखिन पहिल में दोसर में चारिम। अच्छा स्नान बन्दी कऽ कहलिए कहलकै जे अधधीर का त्राण शुद्धि कतबो बाल्टी का बाल्टी देह पर डालैत रहि जेबै तऽ शुद्ध भऽ जेबै जाबत पर्यंत अंदर शुद्धि नहि आयत। शास्त्र कहै छै जे मनः सत्येन शुद्ध्यति बाल्टीनक बाल्टीन देला सँ शुद्ध नहि होइया। कतबो गंगा में डुबकी लगा देबै आ विचार में परिवर्तन नहि हेतै तऽ गंगा मैया की करती किछु नहि कऽ सकै छै। कहलखिन हमरा तऽ एक बेर गलती केलहुँ, माफ कर देलहुँ, आ फेर गलती नहि, तऽ ताहि हेतु आब नहि। लिअ भऽ गेलै, जल लिअ हाथमे। ओम पवित्रेस्तो वैष्णव्यो सवितुर्वः प्रसादोनान्यश्री जे सब नहीं उठलहुँ हँ ओ बुझले अपन ठीके छी, आ जे उठल छलहुँ से आचरण करू। ओम केशवाय नमः, माधवाय नमः, नारायणाय नमः। हाथ धो लिअ। ओम ऋषिकेशाय नमः, गोविंदाय नमः। विनियोगः भो विद्वान पंचमोध्यायः विनियोगः। ओम ध्यान ओम गंगासुरहराणि संगमसले चक्रं समवसायकं हस्ताभिरं कविं कविं सच्चेकं गौरी समभवां क्रियरामाधारभूतं महादुर्गामत्य सरस्वती मन्मते शुद्धादिदेवी श्री महासरस्वत्यै नमः। ओम सर्वादा स्वाहा। आहा लक्ष्मी सुभाभ्यो स्वाभ्यो श्री हरे स्वाहा। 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 देवाय स्वाहा। नमो शिवाय सर्वं नमः स्वाहा। वक्ताय नमः नित्याय गोपी भाते नमो नमः ज्योत्स्नाय जिनु सुखाय सर्वं स्वाहा। कल्याणे वृन्दां विद्ये सिद्धे गुरुवो नमः ऐक्ये गुरुवो श्री समये नमः स्वाहा। दुर्गाय दुर्गाय साय सर्वकार्ये भाते धर्मकृष्णाय गुप्ताय सर्वं स्वाहा। हरि सौम्याय योगाय निराकसे नमो नमः नमो जगत्प्रतिष्ठाय दिव्ये गते नमो नमः स्वाहा। यादेवी शंभुरेषु सुमारी सदेता नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु दिव्ये नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु दिव्ये नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमो नमः स्वाहा। यादेवी शंभुरेषु नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते नमः स्वाहा। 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 स्वाहा। नमस्ते स्वाहा। नमस्ते स्वाहा। नमस्ते स्वाहा स्वाहा। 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 आभ्याम सुपैदागता देव सुमनोहरा स्थिति महाराज वास्यति महाराज स्वाहा। वेदनादि तुलसी कृष्ण के जगत ज्ञान काव्य देवी ज्ञान जपे स्वाहा। के देवी काव्य कृष्ण के एक राम भगवान कुमार के स्वाहा। यानी रत्नानि योग गया स्वामी जो पूर्ण देव के मस्तानी कामना भाजे देव स्वाहा। या वन स्वामी लोक परकार पाई यादव शाय तदैव चे स्वाहा स्वाहा। स्वाहा। यानि चाम्यानि देवे सुगन्धे सुरगे सुजात भूतानि भूतानि तानि ये सोमे स्वाहा। भूतां लोके लोके मन्यामहे सावो स्मान भागचाय भूयो स्वाहा। आदिभाग क्रीडाद पाणि क्रीडाद मेलो आदिभाग महान जलो सुरो भूतं तत्राभाग भूता सुहिला स्वाहा। परमेश्वर भगवान दासने मंदिर वसजोते तत्स्मारकं विक्रम स्वाहा। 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 स्वाहा देवी वाच स्वाहा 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 स्वाहा। हाँ करिए आप अपना सबके जमा के 2-3 वर्ष रहे छे और छठम अध्याय में प्रवेश भगवती के ध्यान और ससव ध्यान ओम नारायण नेत्रत्रयोद्भासिता माला कुंभकपालिनी रजगणा चंद्राधचूड़ांबरां सर्वज्ञेश्वर भैरवांगनिलयां परमावति चिन्तये परमावत्यै नमः। ओम श्रीवाच स्वाहा। स्वाहा तस्य दोषस्य तपाख्यामाकर्यासुरार्चना सक्रोधाब्राहलेख्यानामधिकं धूम्रलोचनं स्वाहा। हे धूम्रलोचना सुखं सुसैन्य परिवारिता धामालय बलादुष्टां केशाकर्षण स्वाहा। अतरित्राणदाकस्य जगोत्तिष्ठते बला सहन्तव्यो परो वापि यशो दत्तमित्येव वा स्वाहा। विष्णुवाच स्वाहा। तेना यत्र सदा शीघ्रं सदैव धूम्रलोचना वृथा सहस्राणां वसुराणां एतं स्वाहा। सविष्पातं ततो देवी तेनाचल संस्थितां विराजोच्यतया इति मूलक्षपरिसुपयो स्वाहा। गजेन्द्रियाय भवते मद्भर्तारमुखे धरोवराण्यां ईशाकर्षण स्वाहा। देव्युवाच स्वाहा। स्वाहा। विष्णुवाच स्वाहा। विद्युत्ता सौम्यधावतापसो धूम्रलोचना हुङ्कारेण योधपस्व साचराणां स्वाहा। अनकृतं स्वाहा। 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 सर्वं चेदितं महात्मा तेन केसरा देव्या वाहनेन स्वाहा। सुर्वातमं देव्या धूम्रलोचनं बलं तक्षेत्रं कृष्ण देवी केसरा स्वाहा। चंडकुलो स्वाहा। हे चंड हे मुंडबले गौरी परिवार स्वाहा। इसी स्वागतस्य मध्वावा यद्वा संसितो यदि तदा शेषाय सर्वे रसुरेर्विहन्यतां स्वाहा। तस्यां हतायां दुष्टायां सिद्धे चारुविपातिः शीघ्रमागम्यतां मध्वा गृहीत्वा तामदामिकां ॐ स्वाहा। अम्बे अम्बिके अम्बालिके नमः कृष्ण सरस्वती स्वतः सुभद्रिका स्वाहा। स्वाहा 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 स्वाहा। अथ सप्तमोत्सवः। ध्यान करो। ध्याये यम रत्नबीजे सुकलपडितं श्रीवलिं श्यामलाङ्गे यस्ते काङ्घ्रिं सरोजे सति सकलधरां वल्लकीं पालयन्ति। आगंगिं शङ्खपात्रां मधुरमधुमदां चित्रकोटः शिवालां श्रीमधुरमाधुर्यै नमः। ओम सर्वाद स्वाहा आज्ञास्य हृदय चक्रमण भोगमा सुरंग हृदयताय लोके स्वाहा ददि सुंदर भोगे विषपाना व्यवस्थितं सुंदर सुंदर शरीर सुखे भारी गणोरे स्वाहा यजपादां आदरो चक्रम मोदराग श्रीरामचंद्राय तद्विक स्वाहा रामोदराज हरि गोविंद कश्यप पशुवन स्वाहा गुरुवे स्वाहा विचंद्र भगवान नर्मदा विभूषण देवी चरो हरि मनस स्वाहा भैरव स्वाहा हरिस्वारवना भगवान भीषण रत्नारत्नायना धारा बोले स्वाहा कवेना विपया घाटे महासन सैयद स्वराणि वक्षे स्वाहा आश्री ग्राम सत्ताई वनटा समोदा स्वाहाय हस्तेना उदय वारणा स्वाहा स्वाहा चरण सर्वं सुराणां विभाजितं कृष्णकटो रुद्रावतां कायुर्वेशनं स्वाहा सर्वस्यै महावीराय विमोचनं महासुरं साईरामं सुरेशं उदय शाश्वतं स्वाहा कालिकाय विमाय भगवान विवरियपाल विमाय सुभोनि लपं स्वाहा तदासाय एवं नानीकाय करावसनाथ स्वाहा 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 ओम अंबायै स्वाहा ओम अंबिकायै स्वाहा ओम अंबालिकायै स्वाहा। अथ अष्टाध्यायः ध्यान आठम अध्याय आठम अरुणां करुणां तरङ्गिराक्षीं हृदवासां कुसुमानचापहस्ताम् अणिमालिभिरावृतां मयूखैर्ग्रहमित्येव भावये भवानि। ओम श्री भवान्यै नमः। ओम विष्णुवाच स्वाहा। कन्ये जने देवे मुंडे च विपादके भवे सदसैन्ये सुक्षैते स्वसुरीश्वरः स्वाहा। तथा गोपबलाधीना चेता सुमाभृताभुवान् उद्योगं सर्वदैवी सैन्यानां दैत्यानामादिदेशः स्वाहा। अद्य स्वर्णोपरैर्जेता सरसीतिर्वायुधा कबूनां चतुरसीतिर्निजातसुमेरुणा स्वाहा। कोटिवीर्याणि पञ्चाशदशराणां कुलानि वै सकलकुलानि भौराणां निगच्छत्वमाद्या स्वाहा। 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 ओम अंबिकायै स्वाहा। ओम अंबालिकायै स्वाहा। अज दशमोत्सवः ध्यान। हे बाप रे बाप, एतऽ सौम्य बढ़ियो भावन पर छियै, सौम्य, एकदम सौम्य। सुरत और वैश्य का जकाँ अहाँ नित्य पाठ करै छी। सूरत और वैश्य या दू गोटे ने भगवती के पूजा केलखिन हँ। या जे अहाँ सब कऽ रहल छी हवन, या हवन छलनि मैया के, आ सामग्री के अभाव भेलै। निज गात्र स्नेहुक्षिता, अपना आप के उत्सर्ग कऽ देलखिन माई के चरण में। या हवने पुत्र 13 अध्याय पढ़ि लेबै जाके हिंदी में। सबसे बड़का गलती स्वभाव मिश्रा जी, एकदम शांत होइयो। आप तो वानप्रस्थ में छियै, कखनो नहि बजलिए। आप सुने के कोशिश, मैया के कृपा। आओ दसम अध्याय में ध्यान में आओ सब गोटे हाथ जोड़। गोटा तहे मारुचिरा रविचंद्र बहने नेत्रा धनुषरयुता कुशपाशूल रम्ये भुजैश्चदधते शिवशक्तिरूपा कामेश्वरी हृदि भजामि हृदि तुलेखा कामेश्वर्यै नमः। बोलिए कामेश्वरी मैया की जय। देखियो ई दसम अध्याय के छी से कामेश्वरी मैया के छियै। सब प्रकार के जे कामना के पूर्ण करै छथिन, एहि भाव से देल जाय आहुति। चलू ओम विष्णुवाच स्वाहा। निशुम्भं यतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः स्वाहा। बलावले पादुष्येतं माधुर्ये करो मावः अन्यासां बलमाश्रित्य युध्यसे यजमानिः स्वाहा। देव्युवाच स्वाहा। एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येतादृशमयेव विसन्तोपतिभूतयः स्वाहा। तथा समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तमौलको एकैवासी तदाम्बिका स्वाहा। देव्युवाच स्वाहा। अहं विभूत्या बहुते रूप देह रूपै यदा स्या तस्य गृहीतमाय एकैव तिष्ठामि आदर्शो भव स्वाहा। विष्णुवाच स्वाहा। तदा प्रवृत्ते युद्धं देव्या शुभस्य भयो तस्यां सर्वदेवानाम् असुराणां च दारुणं स्वाहा। सर्वस्य शिवे सस्ते सदास्ते सेव दारुणै तयोर्युद्धमभूय सर्वलोकभयङ्करं स्वाहा। दिव्यानि स्थानि ससोमुखे यानि धामिका भवन्ति तानि यजेन्द्र सन्तति घातकर्तृभिः स्वाहा। मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवन्ति लीलयोग्रा हुङ्कारोच्चारणाभिः स्वाहा। तथा सरस्वती देवी आच्छादय सोऽसुरा सावितत्वं देवी धनुष्य तेषु स्वाहा। छिन्ने धनुषे यजेन्द्र तथा शक्तिवधारणे दिच्चिच्छेद देवी चक्रेण तामित्यस्य कयस्तां स्वाहा। तदा खड्गमुपादाय सत्यचन्द्रं च भानुमत् अभिभावतदा देवीं दैत्यानामधिपेश्वरः स्वाहा। तस्यापतत एवासु खड्गं चिच्छेद चण्डिका धनुर्मुखे निर्माणे सर्वसार्करावणं स्वाहा। हताश्वास तदा दैत्य छिन्न धन्वाभिसारथे जग्राहमुद्रं घोरामम्बिका निधनोद्यतः स्वाहा। चिच्छेदापततस्तस्य मुद्रं विस्तैस्तरैः तथापि सौभिभावत्तां मुष्टिमुद्रं विवेकवान् स्वाहा। समुष्टिं पादयामास हृदये दैत्यपुङ्गवः देव्या संसारि सा देवी तरेणोरस्य ताडेन स्वाहा। तदप्रहारादिहतो निपतामहीतरे सदैत्यराजः सहसा रुडरेवृतभोक्तितः स्वाहा। उत्पत्ति च प्रक्रियो चे देवी गगनमास्या तत्रापि सा निराधारा युधे तेन चण्डिका स्वाहा। नियुद्धं येतदा दैत्य चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धा मुनि विस्मयकारकं स्वाहा। ततो नियुद्धं सुचिरं कृत्वा तेनामिता सह उत्पात्य भ्रामयामास चेव धरणी तले स्वाहा। सक्षिप्तो धरणी प्राप्य मुष्टिमृत्यं व्यवेदितः अभ्यधावदुष्टात्मा चण्डिका निधने क्षया स्वाहा। तदा ततो देवी सर्वदैत्यजने स्वरं जगत्यां पादयामास भित्त्वा सूर्येण रक्षसे स्वाहा। सकतासुपपादोभ्यां देवी देवी शूलाग्रवीक्षणा चालयन् सर्वामृते साभिर्पीवां सर्वदां स्वाहा। तदा प्रसन्नवज्रं भजे तस्मिन् दुरात्मने जगत्स्वास्थ्यं देवापा निर्मलं सा भुवन्नः स्वाहा। उत्पादमेघाशोल्काये पागासस्ते स्वदेहो सहितो मार्गवाहिन्यस्तथा सत्सत्पादे स्वाहा। ततो देवगणा सर्वे हर्षनिर्भरमानसाः बभूवन्यते तस्मिन् गन्धर्वालिकं स्वाहा। अवादिनस्देवान्यगलितुशासुरोगणाः बभूवन्यास्तावाताः सुप्रभो भूद्दिवाकरः स्वाहा। यत्प्रलुश्चाग्नयः शान्ताः शान्तादित्यनिकस्वराः ॐ स्वाहा। ॐ जय श्री मार्कण्डेय सावर्णीय देवी महात्म्यसमोत्सवासीजलपार्वणस्तु। ओम अम्बे अम्बिके अम्बालिके नमः। स्वाहा। ओम अम्बालिके स्वाहा। ओम अंबिकायै स्वाहा। ओम अंबालिकायै स्वाहा। अर्घ्यादम 11 अध्याय देवी का स्तुति की मैया का है, जगदम्बा का स्तुति है। बालर विद्युति मेन्दु किरीटां तुङ्गदुःखाय नाथाय युक्तां स्मेरमुखीं वरदां पुत्रपाटाभिषेकरां प्रभगे भुवनेशिव भेटिकरां प्रभगे भुवनेशिव। बोलिए भुवनेश्वरी मैया की। की नाम है भुवनेश्वरी। ये भुवन का ईश्वर है, संसार का ईश्वर। करो। ओम ऋषिर्वाच स्वाहा। दिव्याः तत्र महासुरेन्द्रेन्द्रासुरावन्य पुरोगमस्तां कात्यायने दुष्टुपदेश्य विकासिवस्ताविकासिता सा स्वाहा। फले प्रसीद प्रसीद मातर्जगतोऽखिलस्य वृषीतविश्वेश्वरि वाजिनेश्वरि देवी चराचरस्य स्वाहा। जगतस्त्वमेका महेश्वरूपेण यतस्थितासीयमां स्वरूपस्य तदात्मयैतादाप्यायते समलङ्कवीर्ये स्वाहा। त्वं वैष्णवी शक्तिरनन्तवीर्या ससवीदं परमासि माया सम्मोहितं देवि समस्तमेता त्वं मयि प्रसन्ना भुव मुक्तिहेतु स्वाहा। विद्या समस्ता तव देवि भेदास्ति समस्ता सकला जगत्सु मय्यैकया मयैता जाते स्वदेशाभ्यपरापरोऽपि स्वाहा। सर्वभूताय स्वर्गमुखी पुराय स्तुमै भाव भवन्तु ब्रह्मोदय स्वाहा। सर्वसमुद्ररूपेण जगदीशस्ते स्वर्गापवर्तते देवी नारायणी नमोस्तुते स्वाहा। प्राकाष्ठादि रूपेण परिमाण प्रदायिनी विश्वस्तोपते शक्ति स्थान नारायणी नमोस्तुते स्वाहा। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते स्वाहा। सृष्टि स्थिति विनाशानां सतिभूते सनातनी गुणास्ते गुणमयी नारायणी नमोस्तुते स्वाहा। शरणागत दीनाथ विप्राणपरायणे सर्वस्याधिपति देवी नारायणी नमोस्तुते स्वाहा। विमानस्ते ब्रह्माणि उपधारणी संवादे देवी नारायणी नमोस्तुते स्वाहा। दशोरचन्द्राहितरे महावृषभवाणी महेश्वरी स्वरूपिणी नारायणी नमोस्तुते स्वाहा। मयूरकुटुम्बे महासतीधरे नरे होमारी रूपस्थाने नारायणी नमोस्तुते स्वाहा। सर्वजगदासाय गभीर परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते स्वाहा। सुंदर बाला रूपे श्री नारायणी नमोस्तुते स्वाहा। नारायणी नमोस्तुते स्वाहा। क्रीडे महावते सहस्रनामोज्ज्वल नारायणी नमोस्तुते स्वाहा। महावते भरूपे महारवे नारायणी नमोस्तुते स्वाहा। नारायणी नमोस्तुते स्वाहा। लक्ष्मी लक्ष्मी महावते सत्य मुष्टेश्वरेश्वर महाराधि महावते नारायणी नमोस्तुते स्वाहा। वेदे सरस्वती परे भूरि पावृतांसि वेदे प्रसीदे नारायणी नमोस्तुते स्वाहा। सरस्वती में सरस्वती सरस्वती सुगंधि भव्यस्काय कोई देवी नमोस्तुते स्वाहा। एतत् वनं शम्यं लोचनत्र भूषणं पादुनत्र बीजव्यावादि नमोस्तुते स्वाहा। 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 नित्यासु शास्त्रेषु विवेककीर्तेषु वादेषु वाक्येषु तथात्मव्यामवद्वरन्ति महान्तकानि विभ्रामयते नरति विश्वं स्वाहा। रक्षासि यत्रो स्वाहा। स्वाहा। प्रसीद परिपालय सर्वजगतां रसमानया सोदपादपाकजतिवासमहोपसरगां स्वाहा। देवी विश्वाधिकारी दैलोकवासी नाभिव्य लोकानां स्वाहा। यतिवाच स्वाहा। स्वाहा। एवं स्वाहा। स्वाहा। यतिवाच स्वाहा। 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 अम्बिकायै स्वाहा। अम्बालिकायै स्वाहा। ओम द्वादशोत्सवः दाना ओम विद्योत्तामसमप्रभाप्रभवे स्कन्दसिता ईशना कन्या ओम स्वाहा देवी सवैश्वानित्यं स्वच्छमेव स्वाहिता तस्याहं सदापादां नासेस्यां संसरं स्वाहा अलकैतरना सच्चापि सासुरघातनं कीर्तयिष्यति तर्वधनं स्वभनि सुभयो स्वाहा अष्टम्यां च चौकस्यां ब्रह्मां चैव जीवसा सरस्वती प्रत्याभवाहत्योत्तरं स्वाहा स्वाहा सामस्कृतं ये चेतुश्रितोत्थान सावधा भविष्यति नारित्यं न चैव श्रेयोजनं स्वाहा शत्रुदोषाभियुक्तस्य तस्य गोवानराजता तस्यानयोगाग्रादि समविष्यति स्वाहा स्वाहा स्वाहिते श्रोतव्यं संस्कारवत्यावरं स्वस्येन भीतर स्वाहा उत्सर्गास्य शास्त्रो महामारी सर्वभवान् आत्मं स्वयं स्वाहा यत्र तत्र सम्यक् नित्यमाय नमः सदानन्दि मोक्षाय सान्निध्यं तत्र स्थितं स्वाहा परिप्रदाने पूर्णाया पतिकार्ये महोत्सवे सर्वं चरितमुच्चार्यं स्वाम्यमेव च स्वाहा जानता जानता वापि कविपूर्णा प्रभाकरं शिष्याभ्यां पीतावन्ति होमं प्रदानं स्वाहा सर्वकार्ये महापूजा देव तस्मै तस्यां तन्माहात्म्यं सुत्वा प्रतिसंयुता स्वाहा सर्वबाधाविमुक्तो धनान्य स्वदापिता भविष्यो प्रसादेन भविष्यति संशयः स्वाहा श्रुत्वा तन्माहात्म्यं तथा स्वाहा पराक्रमं तीर्थे सुजायते भयाभवान् स्वाहा विभवसंचयव्याधि कल्याणं चोपपद्यते नन्दते परं महात्म्यं सेवदां स्वाहा शान्ति कर्मणि सर्वत्र स्वप्नदर्शने ग्रहपीडासु महात्म्यं श्री नमः स्वाहा उत्सर्गासंयाति ग्रहपीडासु स्वप्नं सर्वविदिष्टं सुस्वप्नमुखायते स्वाहा आलकारिभूतानां बालानां सातिकारकं सकाले भेदे कल्याणे धर्मकरं स्वाहा गुरुपितानां शेषाणां बलहानिकरं परं रक्षो साचानां बलहानिवनासं स्वाहा सर्वमङ्गलकरं महात्म्यं मम सन्निधिकारकं वसुस्वार्य भूमेशा गन्धदीपै सर्वोत्तमै स्वाहा युक्तानां भोजने भूमि प्रोक्षणीये रहति अत्यैश्वरीये भूमे प्रदानि वत्सरेण स्वाहा प्रीतिर्मे क्रियते शास्त्रे सकल सुजने सुजे सुतं हरति पापानि तथा रोगं प्रयच्छति स्वाहा रक्षां करोति भूतेभ्यो जनानां कीर्तनं मम युद्धे सुजनकं स्वाहा अस्मिन् सुजे वैरिकरभयं प्रोत्साहं स्वाहि सुदेव यास्य यास्य स्वाहा ब्रह्मणाचकृतस्तास्तु विचित्रे छन्ति सुभामति अरण्ये प्रान्तरे वापि भावानि परिवारित स्वाहा तस्य कृपारित शून्ये क्रियतो वापि सकृति सिंहत्यात्रा विजातो वावति वामनास्त्रि स्वाहा राज्ञाकृतेन कार्यतो बद्धो बद्धकोटि वा आधुनिको वा वाचेन कोटि महारणे स्वाहा सुतारि सस्तेषु संग्रामे विषारणे सर्वावानासु भोगासु स्वाहा स्मरणमेतच्चरितं करो व्रजेत सकला मम प्रभावा सुखाद्या तस्य वैरस्तदा स्वाहा पूर्णादेवपरायते सर्वश्चरितं मम स्वाहा विष्णुवाच स्वाहा कृत्वा सा भगवती चण्डिका चण्डविक्रमा स्वाहा अस्यां यो देवानां तत्रैव धीयता देवी देवानिरातका स्वायुनारायणा स्वाहा नित्यभागवत सर्वे चक्रुर्विनिहतारया दैत्यास्तदेव्यान्यते सुधे देवरितो स्वाहा जगद्विध्वंसेवस्मिन् महोभ्येतविक्रमेण सुभेत महावीर्य शेषाः पातालमायुः स्वाहा एवं भगवती देवी सारित्यादि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनं स्वाहा हरि तन्मोह्यते विश्वं सेव विश्वं प्रसूयते सायाति राजविज्ञानं कृष्णारितिं प्रयच्छते स्वाहा व्यापकं सकलं ब्रह्माण्डमविजेश्वरा। महाकाल्या महाकाली महामारी स्वरूपया स्वाहा। सेवकाली महामारी सेवशिष्य भवत्यदा स्थितिं करोति भूतानां सेवकाली सनातनी स्वाहा। भवकाली नृणां सेवा लक्ष्मी वृद्धि प्रदायिनी सेवा भावी तथा लक्ष्मी विनाशायोपजायते स्वाहा। सुता संपूजिता पुष्पैर्धूपगन्धारिभिः सदा भगवानी ताम्बुत्राशा धर्मे गतिं शुभां ओम स्वाहा। जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये वनस्पति द्वादशोत्सवार्पणमस्तु। ओम अंबायै स्वाहा स्वाहा। ओम अंबालिकायै स्वाहा। ततः परं महात्रयोदशोत्सवः। आओ 13वां अध्याय और संपूर्ण पाठ पर जे फल से अहि पर भगवती के द्वारा सुरथ और वैश्य के भेटलै। जे तप केला के बाद फल के प्राप्ति एहि अध्याय में छै। जहिना अहाँ सब गोटे हवन कऽ रहल छी अहिना हुनका मार्गदर्शन कयल गेलै। मार्गदर्शन केला के बाद ओ हवन केला आ जहन केला तऽ कहलहुँ कि समर्पण भाव रहे, सामग्री कम हो गया और स्वयं को ई छियै ना, अर्थात तादात्म्य शब्द आयल छै संस्कृत में, एक दोसर में मिल गेलै, महामाया में मिल गेलखिन आ जहन मिल गेलखिन तऽ अपने आप के समर्पण केलखिन। आओ ध्यान। ओम बालार्कमंडलाभासा चतुर्बाहुं त्रिलोचना पाशाङ्कुशपराभेदे धारयन्तीं शिवां भजे महाशिवायै नमः। ओम ऋषिर्वाच स्वाहा। आवाज नहीं आबैया, स्वाहा के आवाज आवाज। ओम एतत्ते कथितं भूपा देवी माहात्म्यमुत्तमम् एवं प्रभाव सा देवी ययेदं धार्यते जगत् स्वाहा। विद्या तथैव क्रियते भगवन् विष्णु मायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः स्वाहा। मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे कामुपैहि महाराज शरणं परमेश्वरे स्वाहा। ओम आराधिता शैव नृणां भूत स्वर्गापवर्गदा स्वाहा। मार्कण्डेय उवाच स्वाहा। यदि तस्य वचः श्रुत्वा श्रुतः स नराधिपः स्वाहा। प्रणिपत्य महाभागं तमर्षिं संसितप्रदं निर्विघ्नोति ममत्वेन राज्यापहरणेन च स्वाहा। जगाम सद्यस्तपसे स च वैश्यो महामुनि संदर्शनार्थमम्बाय नरे पुरीं संस्थितः स्वाहा। ओम स च वैश्यस्तपस्तेवे देवी सुक्तं परं जपं तस्मिन् पुरीणे देव्या कृत्वा मूर्तिं महेमये स्वाहा। अर्हणां चक्रदुष्टस्य पुष्पधूपाग्नितर्पणे निराहारो यदाहारो तन्मनस्कौ समाहितौ स्वाहा। नगदुष्टो परिञ्चैव निजगात्रा श्रीगोक्षिता एवं समाराधयतो श्रीभिर्वर्षैर्यथात्मनो स्वाहा। ओम परितुष्टा जगद्धात्रे प्रत्यक्षं चण्डिका स्वाहा। देव्योवाच स्वाहा। यत् प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत् प्राप्यतां सर्वं परितुष्टा ददामि तत् स्वाहा। मार्कण्डेय उवाच स्वाहा। ततो बभ्रे नृपो राज्य परिभंसन्य अत्रैव च नियमराज्यं हतशत्रो बलं परात् स्वाहा। सोऽपि वैश्यस्ततो ज्ञानं वक्रे निर्विघ्नमानुषः भवेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकां स्वाहा। देव्युवाच स्वाहा। स्वर्गैर्होभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् स्वाहा। हत्वा पुरस्करितं तव तत्र भविष्यते स्वाहा। मृतश्च भूय सम्प्राप्य जन्म देवा विवस्वतः स्वाहा। सावर्णिको नाम मनुर्भवान् भुवि भविष्यते स्वाहा। वैश्यवर्यद्वयायश्च वरोसुमत्तोऽभिवाञ्छितः स्वाहा। तं प्रयच्छामि संसिद्धे तव ज्ञानं भविष्यते स्वाहा। मार्कण्डेय उवाच स्वाहा। यदि दत्त्वा तयोर्देवी यथाभिलषितं वरं स्वाहा। भगवान् करहिता सत्यो भक्त्या ताभ्यामभिस्तुता एवं देव्या वरमलब्ध्वा सुरथा क्षत्रियसभा स्वाहा। सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः स्वाहा। एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः ओम स्वाहा। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये नाम त्रयोदशोत्सवः जगदम्बार्पणमस्तु। ओम अंबायै स्वाहा। ओम अंबिकायै स्वाहा। ओम अंबालिकायै स्वाहा। सब गोटे हाथ में जल लिअ, सबके सामग्री एक एक बेर दऽ दियौ। आब जे बचि गेल ओम वृक्षाभ्यां नमः। ओम ह्रीं दद्रीभ्यां नमः। ओम क्लीं मध्यमाभ्यां नमः। ओम चामुण्डायै लिंगाभ्यां नमः। ओम विच्चेकष्टिकाभ्यां नमः। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चेकष्टिकाभ्यां नमः। ओम ऐं हृदयाय नमः। ओम ह्रीं शिरसे स्वाहा। ओम क्लीं शिखायै वषट्। ओम चामुण्डायै कवचाय हों। ओम विच्चे नेत्रताय वषट्। ओम ऐं ह्रीं चामुण्डायै विच्चे अस्त्राय फट्। ओम अक्षरान्यासः। ओम ऐं नमः शिखायां। ओम ह्रीं नमः दक्षिण नेत्रे। ओम ह्रीं नमः वाम नेत्रे। ओम चामुण्डाय दक्षिण कर्णे। ओम नमः वाम कर्णे। ओम नमः दक्षिण नासापुटे। ओम ऐं नमः वाम नासापुटे। ओम ह्रीं नमः भुजे। ओम चें नमः भुजे। आम सूर्य द्वारा चरण सूर्य जामना औषधि परिवार नमः। असुर पाणी बाई जामना प्रसन्न भाई औषधि सुविधा सरसे स्वाहा। अग्रसर तेज पर चल के ब्राह्मण असुर सुंदर छाय और सार और समय यानी अग्रसर लोगों के लिए कर्म को के चश्मा ब्रह्म स्वाहा करता है। आम सूर्य द्वारा सुंदर चरण सर्वस्य स्वर्ग के सरकार सार और के सरसे संसदीय सुंदर भूत प्राण में भूत प्राय अटल ओम विद्युत्काम समर्पणाम भगवतस्कन्दस्य नाम कन्याभितवार्पितवंसाधस्ताभिरासेविताम् हस्तैश्चक्रगदाशिखेटशिखा सापं तर्जये बिभ्राणमरलात्मिकां सचिधां गजकान्तिनेत्रां वधे। 10 दिन बाद चलो 10 दिन बाद देवता राम हो महा। जलाइए जलाइए 10 गो पापड़ के ऊपर 10 गो दिया राखू आ एकटा के जलने शुरू करिए। पूरब से जलाना शुरू करेंगे। भले जलावन एक आदमी मनीष जलावन। हाँ, एक एक आदमी जलने शुरू करू। एक एक करबै तो हम बड़ी टाइम लगेगा। दू गोटा ध्यान 2 गोटे सकल ए मनीष ओ सोमेश तू डाल दे। एकटा का कनी का कपूर ध्यान आ ओहि में का कपूर में लगा दो। आ क्षेत्रपाल जे लोग जनता से आदमी एला कमिटी जे लोग जगह एक फिर से बाहर है ओकरे बजाओ। ठाढ़ भऽ सकै छी। आहा एकदम देखियौ मैया के कृपा कते काल 2.5 घंटा से ऊपर बैसलियै 3 घंटा लगभग ओते ठाढ़ हेलै कहलियै घुमै लए नहि कहलियै। अहाँ गार्ड गार्ड कनि एगो क्षेत्रपाल फेर बाहर लए जेतै केना भोर में लऽ गेल छल। हेलो चले अक्षत अक्षत पुष्प लीजिए बाएं हाथ में सोमेश। पूर्वे इंद्राय नमः बायां हाथ में रखिए ना बाबू आ थोड़ा सा छोड़िए। पूर्वे इंद्राय नमः अग्नये नमः दक्षिणे यमाय नमः नैऋतये नमः पश्चिमे वरुणाय नमः वायव्यै नमः उत्तरे कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः अनंताय नमः अनंताय नमः। सर्वोपचारार्थे गंधाच पुष्पाणि समर्पयामि। हाँ, जल लीजिए हाथ में। इंद्रादि दस्तिपालेभ्यः सांगेभ्यः सपरिवारेभ्यः सायुधेभ्यः स्वशक्तिकेभ्यः एकान स्वादीपान गदीमा सहत समर्पयामि। हाथ जोड़ करके बोलो सबके भो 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 इंद्रादि थोड़ा सा जल नीचे छोड़ दीजिए। ध्यान चंद्रपाल देवता भो नमः। आगा बढ़े कर पूजा करके पासा पूजा कयल जाइ छै। आगा बढ़ा। हाँ, गंधाक्षर पुष्पाणि समर्पयामि नमः। चंद्रपालाय नमो नमः। एतानि पाद्यानि भाषमणि स्नानि पुण्याचमणि चंद्रपाल देवताभ्यो नमः। गंधाक्षर पुष्पाणि समर्पयामि धूपं आघ्रापयामि दीपं दर्शयामि यथा भागं नैवेद्यं मिठाई सब हो किछ जलाशमणियं समर्पयामि नमः। प्रार्थना पूर्वकं नमस्कार। हाँ, किछु पाइयो ओकरा देबाक छै। महादेव ऐसा कोनो नहीं छै, सबटा अहीं सबक छी। 100 रुपैआ ओकरा देबाक छै। हाँ, ओकरा देबाक छै। हाँ, बैठ जाओ बाबू। हे बाबू, हे छोटू, इधर देख मेरी तरफ। ये लेके जाना है बाहर, छोड़ देना, ऐसे उठा लेना, इधर देख, और फिर भगवान को प्रणाम करके आ जाइएगा। ठीक है? तो आपका वो पारिश्रमिक दिया जा रहा है, आप जो मेहनत करोगे उसके लिए वो दक्षिणा रखा है, वो ले लीजिएगा और छोड़। ठीक है, आइए प्रणाम करो सभी के मले। ओम भूर्भुवस्वः भू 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 भू। सुमेश हाथ जोड़िए बोलिए भो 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 भो। क्षेत्रपाल क्षेत्रपाल स्वम स्वम क्षेत्रम क्षेत्रम रक्ष रक्ष हरि रक्ष यज्ञम यज्ञ परिरक्ष परिरक्ष मम मम सपरिवारस्य परिवारस्य अभ्युदयम अभ्युदयम कुरु कुरु आयु आयु कर्ता क्षेमकर्ता क्षेमकर्ता शांतिकर्ता शांतिकर्ता पुष्टिकर्ता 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 निर्विघ्न करता निर्विघ्न करता वरदु वरदु भव भव अनेन परिणामेन क्षेत्रपाल प्रियता नाम नमस्करोमि प्रणमामि। बोलिए दयामय भगवान की जय। बाबू अरे सुमेर तो तिलक कर दीजिए बच्चे को। ओम आया ओम चंदनस्य महादेव पुण्यं पवित्रं पावनासनाः बला भारतेन लक्ष्मी श्रेष्ठ सर्वरा। ओम भूर्भुवः स्वाहा। उठा ले बाबू मनीष जल का छींटा दो। ओम यो हो शांति सर्वांगादि हे पृथ्वी शांति नामः शांति उठाओ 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 उठाओ। आ सोमेश को उपस्थिति में बुला लिया। बस पूर्णाहुति गते नमो नमः गन्धाक्षर पुष्पाणि समर्पयामि नमः। ओम नारदः सबके आप ठाढ़ भ जाओ। महामाया की जय। सबका हाथ में दियो। की जय। सबके लऽ लिअ। जे सब व्रत में छी से सब पूर्णाहुति कऽ सकै छी। एहि प्रांगण में जे उपस्थित भक्तगण व्रत में छै ओ सब पूर्णाहुति में भाग लऽ सकै छी। आइए सब गोटा आउ, ओनाहुओ सब ठाढ़ जरूर भऽ जाय, बैसल कियो नहि रही। बैसल कोषाध्यक्ष महोदय के कनि उठा दियौ, बड़ भेली कोष में जमा, आब कनि ठाढ़ भऽ जाय। आउ। हरि ओम मूर्धानां दिवो हरसे पृथिव्यां वैश्वानरं एक बेर बौआ रे पहले घूमो, बढ़ियो आगा बढ़ो, बढ़ियो आगा बढ़िए और हां घूमे। ओम जय जय धाम त्वमेव शरणं प्रभो। महारानी की जय। आप सबके प्रदक्षिणा कर लो, प्रणाम करो, झिल का प्रणाम। आब सब गोटे हाथ में कनी कर्म दक्षिणा करो, कर्म दक्षिणा लीजिए, जल लीजिए, इस दक्षिणा हाथ में रखिए। शिव मुकेश हाँ लिया सब गोटे कर्म दक्षिणा। ओम इत्यादि व्यवस्था संकीर्ति ग्रहण का विशेष संस्कार आंसू के दिखाओ सकल शास्त्र सूत्र स्मृति पुराणों को फल प्राप्ति अर्थम गोत्र अपन अपन गोत्र अपन अपन नाम सर्व अहम अस्मिन् दुर्गा होम कर्म कर्माणि सान्यता सिद्ध्यर्थम जतीयमान एतावत् द्रव्यमूल्य हिरण्यमग्नि देवतं यथा तथा नाम गोत्राय ब्राह्मणाय दक्षिणा धातुमहं उत्सृज्ये। दक्षिणा हाथ में लऽ नीचा में राखि दियौ, छोड़ि दियौ। आसन के तर में जल लिअ, आसन के तर में जल लऽ कऽ माथ में जल लगा लिअ। यस्य स्मृत्या च नामोक्त्या तते यज्ञ संभोग सत्यो वन्दे ओम विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। विष्णुवस्य परिपूर्णमस्तु, अस्तु परिपूर्णम्, अस्तु परिपूर्णम्, अस्तु परिपूर्णम्। महामाया स्वरूपी का परिपूर्णता का आशीर्वाद प्रदान करे, एहन शुभकामना, मंगल कामना। जय माता की। हे मनीष क्रियायुगम हम क्रियायुगम जय माता की। हे कश्यप शांति दुर्गा महारानी की जय। अब अगर कपूर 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 हम ज्वाला मारेंगे। आइए मिश्रा जी अहाँके एहने चर्चा भेल छलै। हे महादेव जय माता। नहीं बुझि गेलियै, बुझि गेलियै। जय गोविंद, जय गोविंद। हमरा भेल जे नहि मैया किछु तऽ सुनथिन जरूर। चलो ओम ज्वाला मारेंगे नमो नमः। जय ज्वाला फल ज्वाला ज्वाला का समंडल नैलोक्य ज्वाला ज्वाला देवी नमोस्तुते। मनीष कनी एगो दूगो कपूर लऽ कऽ मैया के लग में सेहो पड़िया दऽ, एहि दुआरे ओतो बलि भऽ जेतै। और जब बेसी दिया हुआ तो सब मंडल पर लगे कनी कनी कपूर भऽ गेलै। ओम कर्पूर गौरा करुणा सदा। भगवती महाभोला कोटि भद्रकाली ह्रीं सर्वशक्ति स्वरूपिण्ये श्री सिद्धिदात्रियै नमो नमः। बोलिए सिद्धिदात्री मैया की जय। अर्घवंदन सप्तयं भागवतो ध्रुवे पर्यन्तं मनुष्याणां ब्रह्माभ्यां व्यवो हरे। बोलिए श्यावती रामचंद्र भगवान की, श्री राधा कृष्ण भगवान की, भोगावती महादेव की, यज्ञ भगवान की, आज के आनंद की जय। काला बोल साची दरबार की, सदगुरुदेव भगवान की। नमः पार्वती पतये। हर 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 शिव शंभो। सब गोटे का बहुत आशीर्वाद और पूर्ण उठा पूर्ण सकल शास्त्र स्मृति ब्रह्म फलकाभ्यर्थम इदं पूर्णपात्रं यथा गोत्राय ब्राह्मणाय दक्षिणां दातुम् अहम् उत्सृज्येतः। बस बहुत मंगल कामना शुभकामना सबके प्रिय छी। भगवती सबका कल्याण करे एहन मंगल कामना। जय माता। पुनः संध्याकालीन बेला में फेर आरती। ठीक आब हाँ दू गोटे एहिठाम बैस कऽ आसन सब झाड़ि कऽ मंदिर पर पहुंचाउ। ई सब सामान सब पैर नहि लगबाक चाही। एकरा एहिमे ध्यान से सब चीज के अपना अपना स्थान पर पहुंच जेबाक चाही। ई नहि लगै जे भऽ गेलै आ सबटा एहि पर ध्यान राखल जाय। जय माता। सब गोटे आरती लऽ लिअ, आरती लिअ सब। अपने देख रहल छलहुँ मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के हवन कार्यक्रम। आब हवन कार्यक्रम समाप्त भेल। आप देख रहे थे रोहिणी से मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के उपरांत आज हवन कार्यक्रम का सीधा प्रसारण। अब हवन कार्यक्रम समाप्त हो गया, पूर्णाहुति दी गई। मिथिला सेवा संस्थान से रोहिणी के सेक्टर 16 से मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा का सीधा प्रसारण मिथिला टीवी पर आप देख रहे थे। हवन सामग्री, हवन कार्यक्रम का सीधा प्रसारण। हाँ हम ही बाकी छी। हाँ हाँ एखन तक चलिए रहल है। पंडित जी पैकेट जे पैकेट में साइड से कोशिश करै आरती में रहबै ने एक बेर हमरा इंडिकेट करब आरती के टाइम, ठीक छै ना? अपने कतौ आयल छियै एखन? एखन कतौ आयल छियै? अपने मैथिली बुझै छियै? आप मैथिली समझती हैं? अच्छा, कहाँ आई हैं आप? दुर्गा पंडाल में सेक्टर 16 दर्शन करने माता का। आप जो दुर्गा पूजा में आई है माता दुर्गा की दर्शन करने के लिए, यहाँ आकर के कैसा लगा? अच्छा लगा, बहुत अच्छा लगा। क्या मांगी है माँ से आज आप? माँ से तो मांगे हैं, मन में है, बहुत कुछ मांगे हैं। बहुत बहुत धन्यवाद। अभी माँ से तो प्रसाद मिला है। उम्हरो देखा दे जाए, उम्हर ओहि कात, उम्हर नहि जा, गुजर चलै छै। इजाजत। मिथिला सेवा संस्थान द्वारा आयोजित दुर्गा पूजा के हवन कार्यक्रम के समापन के बाद हम आइ के लाइव के आब समाप्त करल जा रहल छी। थोड़े देर में हम देखब कि जखन हम देखै छी कि केओ अगर वार्ता के इस बात चाहता है तो उनका फेर मिथिला सेवा संस्थान सेक्टर 16 रोहिणी। मिथिला सेवा संस्थान सेक्टर 16 से सीधा प्रसारण मिथिला टीवी पर, मिथिला टीवी आप तक पहुंचा रहा है। यूट्यूब, फेसबुक, ट्विटर कहीं भी आप देख सकते हैं। मिथिला टीवी पर अगर आप अपने कार्यक्रम का सीधा प्रसारण करवा देश के किसी भी कोना से कराना चाहते हैं तो आप संपर्क करें और संपर्क सूत्र है मिथिला टीवी का 9971362584। मैं पुनः एक बार नंबर देता हूँ, 9971362584 मिथिला टीवी का पता है, नंबर है जिस पर कि आप संपर्क कर सकते हैं। आप हम ई कार्यक्रम लाइव प्रसारण के रोकि रहल और समाप्त कर रहल छी। अपने सब देखलहुँ, देख लेल अपने सबके बहुत बहुत धन्यवाद।